गणेशपुराणं क्रीडाखण्ड दशमोऽध्यायः नानानामनिरूपणम्। कवच ततस्तु पञ्चमे वर्षे सच्चौलं व्रतबन्धनं चकार कश्यपो धीमान् सूत्रोक्तविधिना शुभम्। शुभे मुहूर्ते लग्ने च ब्राह्मणैर्वेदपारगैः आकारिता शिष्यगणैर्देवदानवराक्षसाः मुनयो यक्षनागाश्च तथा राजर्षयोऽपि च वैश्यशूद्रास्तथायता नानोपायनपाणयः ववदुर्बहुवाद्यानि नृदेवैराहतानि च। गणेशपूजनं चक्रे स्वस्तिवाचनमेव च मण्डपस्थापनं चक्रे मातृकापूजनस्तथा चकाराभ्युदयश्राद्धं ब्राह्मणानां तथार्चनं सुहृदां वस्त्रदानं च चकार स यथार्हतः अन्येषां च तथा तेऽपि वस्त्राणि निदधुः पुनः होमान्ते पुनरानर्च ब्राह्मणान् कश्यपस्ततः अन्तःपटं वेदिकायां धरयित्वा सत्वरम् कृत्वाग्निस्थापनं पूर्वम् उपनिन्युश्च बालकम् सुवासिन्यो ब्राह्मणास्तम् अक्षताभैरवाकिरन् तन्मध्ये राक्षसा पञ्च सुदुष्टा ब्रह्मलिङ्गिनः अस्त्रैस्तमाकिरन् दुष्टास्तत्प्राणहरणेच्छय विघातश्चैव पिङ्गाक्षो विशालपिङ्गलस्थता चपलश्च महापुण्ड्रा अक्षमाला विभूषिताः जलपात्रभृतोऽनर्घ्ये वस्त्राम्बरधरा शुभाः विशीर्णो जायत देहः कुमारस्येतदस्रतः ज्ञात्वा कुमारस्तान् दुष्टान् मन्त्रयामास तण्डुलान् महोत्कट प्रचिक्षेप तण्डुलान् पञ्चसु तदैव निर्गतप्राणा निजरूपं समाश्रिताः करालापतिता भूमौ विशीर्णा दशयोजनम् वज्राघाताद् यथा पेतुर्गिरयस्तु बिढौजसः कोलाहलो महानासीत् रजसाच्चादिता दिशः कथं व्यापादिता पञ्च राक्षसा कूटरूपिणः क्षणेनानेन बालेन न जानीम् ओक्केला अमुम् अवतीर्णा भुवो भारं हर्तुं किं परमेश्वरः एवं ततो गरिष्ठे ते ब्रह्माद्या देवतागणाः ववर्षो पुष्पवर्षाणि विमानवरमाश्रिताः नीतेषु तेषु प्रेतेषु ब्राह्मणा कश्यपोऽपि च उपनीते तत्र शिशो वासश्च मेखलामपि उपवीता जिने दण्डं ददुस्तस्मै स्वमन्त्रतः ततोऽञ्जलिं पूरयित्वा प्रोद्वीक्ष्य मण्डलं रवेः होमं सर्वं समाप्यैनं सावित्रीं कश्यपोऽब्रवीत्
पादमर्धं ततः सर्वां भिक्षां माता पुरा ददौ असंख्यातास्ततो भिक्षा दुदुस्ते सर्व आगताः उपदिश्य ततश्चैनं शौचाचाराननेकशः पुनश्च ब्राह्मणान् पूज्य वासांसि काञ्चनं चगाः महत्यरिष्टेति तेऽस्मिन् स्थेभ्यो भक्त्या ददौ मुनिः वसिष्ठं स्तं सभामध्ये निनाय ब्रह्मणोऽन्तिकम् सोऽपि कमण्डलुजलैरस्य तीर्थं गृहीतवान् सर्वदा विकसत्पद्मं ददावस्मै करस्थितम् ब्रह्मणस्पतिरित्येवं नाम चक्रे तदास्य सः सम्पूज्य नाम चक्रेस्य भारभूतिर्बृहस्पतिः रत्नमालां ददोच्चास्मै कुबेरोऽपि गलस्थिताम् सुरानन्देति नामास्य सम्पूज्य च चकारः सर्वप्रियेति नामास्य दत्त्वा पाशमपाम्पतिः शृण्वत्सु सुरसङ्घेषु चकार शङ्करोऽपि च त्रिशूलं डमरुं दत्त्वा विरूपाक्षेति चाभ्यदत् दत्त्वा चन्द्रकलां नाम भालचन्द्रेति चाकरोत् रामस्य जननी चास्मै सखी बालाय चार्पयत् परशुं परशुहस्तेति नाम चक्रे स्फुटं मुदा पुनः सम्पूज्य सिंहं सा ददो वाहनमुत्तमम् सिंहवाहन इत्येवं चक्रे नामातिसुन्दरम् उपादिश दुष्टनाशं कुरु शीघ्रं विनायक सागरो द्विजरूपेण मुक्तमालां ददावथ मालाधरेति नामास्य कृतवान् परिपूज्य च आसनार्थं ततस्तस्मै शेषस्वात्मानमर्पयत् फणिराजासनेत्येवं नाम चक्रे स्वयं मुदा दाहशक्तिं ददौ वह्नेर्धनञ्जयेति नाम च प्रभञ्जनेति नामास्मै वायुश्च बलमुच्चकैः एवं सर्वे यथाशक्त्या दत्त्वा नामानि चक्रिरे तेषां निर्वचने शक्तिर्न कस्याप्ये भवेन्मुने अपुपूजन्न चैनं स शक्रो मदविमोहितः न वा किञ्चित् ददौ चैनम् उपायन वरं शुभम् अहं त्रिलोक्येनमित सुरेशो वृद्धो मृताशी लघुमर्थकं तम् गजेन्द्रगामी हरिशूलपाणि प्रपूजितः कश्यपजं नमस्ये सिंहो यथा नातितृणं समुद्रपल्वलोदकम् न याचति तथान्यं वा कल्पवृक्षोऽखिलं ददत् एवं तस्याशयं बुद्ध्वा कश्यप प्रणिधानवान् वाच धर्मसंयुक्तं वचस्तद्धितकाम्यया यत्राद्भुतानि कर्माणि यत्र स्युश्च गुणाकराः स नमस्यश्च पूज्यश्च ब्राह्मणोऽपि च निर्गुणः स नमस्यश्च पूज्यश्च ब्राह्मणोऽपि च निर्गुणः इति श्रीगणेशपुराणे क्रीडाखण्डे नानानाम निरूपणं नाम 10मोऽध्यायः।